श्री लक्ष्मीनारायण उमामहेश्वर आदित्यादि नवग्रह स्वरूपेभ्यः श्री लक्ष्मीनारायण उमामहेश्वर आदित्यादि नवग्रह प्रीत्यर्थं स्वस्ति पुण्याः वाचन मंत्र जप दक्षिण मनसोत्साह परिमित हिरण्यं तुभ्यमहं संप्रदते नमः। ओम वास्तु प्रदजाने हस्तान्त्वावेशोरमेवो भवानः यत्मे महे प्रचदन्ना चिदस्वजन्न यदद्वपदे चञ्चलस्पदे स्पदे षट्मया सकुंसदा देदक्षे भैरन्वया गातुमत्या आवाक्षेम पदयोगे वरन्नादो जम्पातस्वस्य विस्तदानः वास्तु स्पदे विश्वारूपाण्या सखा सुषेव येदिनः संकृतपात्रे ताम्बूलपुष्पोपचारार्थमर्पयामि। वनमाले गदेशाङ्गे सङ्गे सप्तवार कल्याण वेंकटेश्वर व्रत संपूर्णता समयेन वेंकटेश्वर व्रत शांति कल्याणोत्सव समयेन ब्राह्मण पृथ्वीकरणं करिष्ये ब्राह्मण पूजां करिष्ये अस्मदर्थं भवन्तः कुर्वन्तु वेंकटेश्वर देवता कल्याणार्थं अस्मदर्थं कुर्वन्तु अस्मदर्थं भवन्तः कुर्वन्तु वेंकटेश्वर कल्याणं दिग्विजयोस्तु तथास्तु।
ప్రార్థనాపూర్వక నమస్కారం సమర్పయామి. ఓం లోకమాలకమావాహయామి స్థాపయామి పూజయామి. దుర్గాని విశ్వనామే వసింధం దుర్గాత్యగ్నిః. లోకమాలకమాలకమావాహయామి స్థాపయామి పూజయామి. सूर्यग्रहमावाहयामि स्थापयामि पूजयामि. ओम चन्द्रारिष्टेनाक्षरा परमे व्यामन्न सांगं सायिदं दवाहनं शक्तिवत्नेवतवानमेतो वददेवता प्रत्येवताय सूर्यग्रहस्य आग्नेय दिग्भागे चन्द्रग्रहमावाहयामि स्थापयामि पूजयामि. ओम याष्टेत सम्राट्टे पूजाञ्चकारये ज्ञानं प्रवक्ष्यामि रोगपीडापशान्तये. ओम अग्निर्मूर्धादवक्कवत्वले पृथिव्यायं शर्म संप्रदा क्षेत्रस्य वदनामयगो हितेने वदयामसे पुष्पं पोषयित्रवादनां मृणाते दृते प्रवक्ष्यामि बुद्धिपीडोपशान्तये. ओम उद्भज्यस्वाग्नेन्द्रजाग्नेन विष्टापूर्ते सकुलसृजे धामयं च सहस्राक्ष सहस्रपालं विश्वदारुत्वादशदशाङ्कुलं साङ्गं सायिदं दवाहनं शक्तिवत्ने पुत्रवारमेदो अधिदेवता प्रत्येवता देवता सूर्यग्रहस्य ईशान्यदिग्भागे बुधग्रहमावाहयामि स्थापयामि पूजयामि. पूर्वराष्ट्रे सम्राट्टे गुरुपूजाञ्चकारये ज्ञानं प्रवक्ष्यामि सर्वपीडापशान्तये. ओम बृहस्पते अधिधर्यामध्यमध्यभाजगतमज्जनेषु गच्छवदत्य प्रजादतस्मादुत्रमणं देहि चित्रं ब्रह्मयज्ञानं प्रथमं पुरस्ताद्विधीमतस्सृतो वेदावः तजो नमशतश्च विवः विश्वदस्पति हवामहे जनेभ्यः अस्माकमस्तु केवलः. साङ्गं सायिदं दवाहनं देवदेवतवारमेदो अधिदेवता प्रत्येवता देवता सूर्यग्रहस्य उत्तरदिग्भागे बृहस्पतिग्रहमावाहयामि स्थापयामि पूजयामि. शुक्रामात्मनपापसृतः यमाय दोदाभिः यज्ञागच्छत्यग्निदूतो अलङ्कृतः प्रजापतेरत्वदेदान्यन्यो विश्वा जातानि परिता बभूव रामायामि स्थापयामि पूजयामि. ओम प्राक्वरिष्ठेन सम्राट्टे राहुपूजाञ्चकारये ज्ञानं प्रवक्ष्यामि चक्षुः पीडापशान्तये. ओम गयानश्चित्राभवदोदे सदावृतस्तखा प्रतिष्ठया वृता आयङ्गोः पुष्टिरक्रमे जन्मातरं पुनः नमोऽस्तु सर्पेभ्यो जयकेजमृतवेमनो अन्तरिक्षेजे देवतेभ्यः सर्पेभ्यो नमः. साङ्गं सायिदं दवाहनं शक्तिवत्ने पुत्रवारमेदो अधिदेवता प्रत्येवता देवता सूर्यग्रहस्य नैऋत्यदिग्भागे राहुग्रहमावाहयामि स्थापयामि पूजयामि. वारमेदो अधिदेवता प्रत्येवता देवता सूर्यग्रहस्य वायुदिग्भागे त्रिगणमावाहयामि स्थापयामि पूजयामि. ओम आदित्याय च सोमाय मंगलाय बुधाय च राहवे केतवे नमः. देवता प्रत्येवता देवता आदित्याग्रह देवता प्रसाद सिद्धिरस्तु तथास्तु. अष्टदिक्पालक पूजार्चनं आवाहनं करिष्ये. विश्वदस्पति हवामहे जनेभ्यः अस्माकमस्तु केवलः परिवारसमेत पूर्वदिग्भागे पूजयामि. अत्यन्तो तम्रुणैव हे होदारं विश्ववेदस्य चक्रदं सांगज परिवारसमेत आग्नेय दिग्भागे अग्निं दिक्पालकमावाहयामि स्थापयामि पूजयामि. यमाय सोमगौ सुरदयमाय दोदाभिः यज्ञागच्छत्यग्निदूतो अलङ्कृतः सांगज परिवारसमेत दक्षिण दिग्भागे यमं दिक्पालकमावाहयामि स्थापयामि पूजयामि. सांगज परिवारसमेत नैऋत्य
दिग्भागे नृतिं दिक्पालकमावाहयामि स्थापयामि पूजयामि इमम्मे वर्णस्वदेहमध्याचमृडयात् राजके परिवारसमेत पश्चिम दिग्भागे वर्णं दिक्पालकमावाहयामि स्थापयामि पूजयामि समवाय प्रदस्पदे तस्यजानादरता परिवारसमेत वायु दिग्भागे वायुं दिक्पालकमावाहयामि स्थापयामि पूजयामि सोमो धेनुकं सोमानवन्तमाशको सोमो वीरं कर्मण्यं ददातो साम्यं विदध्यको सभेजं पितुश्रवणयो ददात तस्मै परिवारसमेत उत्तर दिग्भागे कुबेरं दिक्पालकमावाहयामि स्थापयामि पूजयामि समीशानञ्जगनस्तस्तदस्पयो धयञ्जन्मवसे होमहे वयो नोचधापेत सामदत्कृते रक्षिता वायुर्दब्धस्वस्थजने परिवारसमेत ईशान्य दिग्भागे ईशान्य दिक्पालकमावाहयामि स्थापयामि पूजयामि ओद्भभूषणभूतजेदिष्टा देवो न सविता सर्वलोकैकनाथो साङ्गं सायुधं सवाहनं शक्तिभक्ति पुत्रपरिवारसमेतो अलिवेलुङ्गापद्मनाभदेवमेन श्री श्रीनिवासस्वामिने नमः आवाहयामि स्थापयामि पूजयामि नमः पैदे सर्वजगन्नाथ यावत् पूजामि तावत्कम्रे देवावेन बिम्बे स्पन्दनिधिं गुरु वेङ्कटेशाय नमः स्थिरो भवान् वेङ्कटेशाय नमः ध्यायामि ध्यानं समर्पयामि श्री वेंकटेशाय नमः आवाहयामि श्री वेंकटेशाय नमः रत्नकैलहेम सिंहासनानि श्री वेंकटेशाय नमः समर्पयामि समर्पयामि श्री वेंकटेशाय नमः अर्घ्यं समर्पयामि श्री वेंकटेशाय नमः आचमनीयं समर्पयामि श्री वेंकटेशाय नमः స్నానం ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద ఓం వెంకటేశాయ నమః అనుకుంటూ చేస్తుండండి ఓం ఆవో ఇష్టావయో భవస్తానవోర్జేదదాదన శివదమోరజస్తస్య వాజే దేహనా రంగమామ భోజస్య క్షయాయ జన్మధా వెంకటేశ్వరాయ నమః సిద్ధోదక స్నానం సమర్పయామి స్నానానంతరం ధారణం సమర్పయామి శ్రీ కళ్యాణ వెంకటేశ్వరాయ నమః జలి క్షీరోదకేన స్నాపయామి సుధమేదునే విశ్వదస్వమవృష్ణియో వాజస్య సంగదే పురుషా పురుషః సహస్రపాదోనిం విశ్వతో భృత్వా వెంకటేశాయ నమః స్నాపయామి క్షీరస్నానానంతరం దుగ్ధాజమనీం సమర్పయామి మహేరణాయ చక్షసే భూతమోరధస్తస్య భాజయతే హనః ఉషదేవ ఆదరః రంగమామ భోజశ్చక్షయా తదన్వధా ఆపో జనయథా జనః వెంకటేశ్వరాయ నమః శుద్ధోదక స్నానానంతరే దధ్నా స్నాపయామి ఓం ధరిక్రావణారిషో దుష్టారస్వస్య వాజినః పురుష ఏవేదగం సర్వం ఉమామృతత్వస్యేషానః శ్రీ వెంకటేశాయ నమః దధ్నాస్తపయామి శుద్ధోదకం మహేరణాయ చక్షసే శివదమోదస్తస్య భాదయ దేహనః స్నానానంతరం ఆజ్యేన స్నాపయామి తేజోసి దేవావస్తవిదోత్తునాదక్షిత్రేణ పవిత్రేణ వసో యదన్నేనాతిరోహతే తదోధ్యాయాగుశ్చ పూరుషః మధుమాదారదాయతే మధుచ్చరంతి సింధవః మధురక్తభుషోజసి మధుమత్వాద్భిరఘోరజః మధుమాన్నవనస్పధర్మసమాగో అస్తు సుపాదస్యామృతం దివే ఆరోస్యేహ భవాత్ పునః ఉషదేవ మాతరః ఆపో జనయథా జనః స్నానానంతరే శంకరయా స్నాపయామి స్వాదరింద్రాయ భవేత్ నామ్నే
तन्मानाः अभद्रं पुरुषं पशु वेङ्कटेशाय नमः मलोदकाय धाशक्ति पंचामृत स्नानानि समर्पयामि आभोष्टाम योगवस्थानभो दक्षयायुर्वदा आभोदयभाजनः योगां पुष्पं वेद पुष्पवान् प्रजावान् पुष्पवान् भवति वावां पुष्पं पुष्पवान् प्रजावान् पुष्पवान् भवति श्री कल्याण वेंकटेश्वराय नमः पुष्पोदकानि समर्पयामि पुष्पोपां पुष्पं वेद पुष्पवान् प्रजावान् पुष्पवान् भवति पुष्पवान् प्रजावान् पुष्पवान् भवति वेंकटेश्वराय नमः पुष्पोदक स्नानं समर्पयामि स्नानानन्तरं उद्धारवनेन समर्पयामि स्नानानन्तरं शुद्धाचमनेन समर्पयामि परिधयः सप्त समिधः कृताः यज्ञं तन्मानाः अभद्रं पुरुषं पशु यज्ञं परिध प्रोक्षन्नो पुरुषं जातनकृतः देवाय जन्ता स्वाध्यार्षयश्च ये यज्ञात् सर्वहुतः एकेतो भयादतः यज्ञे तस्मात् ज्ञाता जावयः पुरुषं जददुः कल्पयन्तु कावूरोपादावुच्यते ब्राह्मणस्य मघमासे बाहुराजन्यः कृतः पुरोदस्य यद्वैश्यः भद्रागो शूद्रो अजायत चन्द्रमा मनसो जातः सूर्यो अजायत इन्द्रश्चाग्निश्च प्राणात् वायुरजायत आभ्य आसीदन्तरिक्षम् श्रेष्ठोऽद्यौ सर्वमत्तदा श्रोत्रात् तथा लोकागो वकल्पयन् अहमेदं पुरुषं उदयादो मरणीं सवन्नरस्वजा हिरण्मये लक्ष्मीं जातवेदो ममावह महाभजातवेदो लक्ष्मी मनपगामिनी यस्यां हिरण्यं विन्देयं गामश्वं पुरुषाणहो अश्वपूर्वामृतमध्याम् हसयादप्रबोधने हिरण् देवे ममह्वये स्फीर्मा देवी जुषताम् स्मितां हिरण्यप्राकारामार्द्राञ्जलन्तीं तृप्तां तर्पयन्ते स्थितां पद्मवर्णां तामिहो बह्वये श्रियो चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियल्लोके देवदुष्टामुदारां तां पद्मदेवीं शरणमहं प्रपद्ये लक्ष्मीर्मे उभयगमां देवजगः कीर्तिश्च मणिनासः भूतोऽस्मि राधिञ्च सर्वाण्युन्नतमेत्रः गन्धद्वारां दुरादर्शां नित्यपुष्टाङ्गरीषणी ईश्वरे गो सर्वभूतशय मे कुले मातरौ पद्ममालिनी आपस्रगन्तु दिग्धानि दिग्ने तव समे गृहे देवीं मातरौ श्रियं वासय मे कुले आर्द्रां यष्कर्णीं यष्टिं सुवर्णां हेम मालिनीं सूर्यां हिरण्मये लक्ष्मीं जातवेदो ममावह वेद लक्ष्मी मनपगामिनी यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषाणहो देवी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् पुरुषो हवै नारायणो गामयत प्रजा स्मृते नारायणात् प्राणो जायते सर्वेन्द्रियाणि च वायुर्ज्योतिरापः पृथिवी शङ्करश्च नारायणः पृथिव्यो च नारायणः कालश्च नारायणः दिशश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः नारायण एवेदगो सर्वो भूतं यच्च भव्यम् निष्कलं निरञ्जनो निर्विघ्नमात्रम् ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनो सर्वभूतस्थमेकं नारायणो कारणरूपमकार परब्रह्मो सर्वशिरो योधीते सागरधी
सकृतं पापं नाशयति सर्ववेद पारायण पुण्यो लभते नारायण सायुज्यमवाप्नोति नारायण मञ्जरेन्द्रो मञ्जरे वासुदेवो मञ्जरहोता वरुणो जातवेदा विषयेन देवानशेर्या पाहिनो मन्यो तपसा सदोषा मन्यो तपसस्तमे यान्तपसा युजा विजय शत्रुणो मित्रः मित्रः सोऽन्या बलात्मनः सप्तवार व्रत संपूर्णता समयेन सप्तवार दीपाराधनं वेंकटेश्वर दीपाराधनानि करिष्ये। ओम गोविंद लक्ष्मीनारायणस्वरूपाय देवदेवताभ्यो नमः। ध्यानकरणार्थं गन्धादि कुङ्कुम विलेपनमहिता समर्पयामि। कनकाभरणौ समर्पयामि। देवदेवताभ्यो नमः। अलङ्करणार्थो पुष्पमालिकां समर्पयामि। मधुसूदनाय नमः, अमृताय नमः, माधवाय नमः, कृष्णाय नमः, श्रीहरये नमः, ज्ञानपञ्जराय नमः,
श्रीवत्सवक्षसे नमः सर्वेशाय नमः गोपालाय नमः पुरुषोत्तमाय नमः गोपीश्वराय नमः परञ्ज्योतिषे नमः वैकुण्ठपदये नमः अभ्यजाय नमः सुधातनवे नमः यादवेन्द्राय नमः नित्ययौवनरूपवते नमः चतुर्वेदात्मकाय नमः विष्णुवे नमः अच्युताय नमः पद्मनीप्रियाय नमः धारापदये नमः सरपदये नमः निर्मलाय नमः देवपूजिताय नमः चतुर्भुजाय नमः चक्रधराय नमः त्रिजाम्ने नमः त्रिगुणाश्रियाय नमः निर्विकल्पाय नमः निष्कलंकाय नमः निरान्तकाय नमः निरञ्जनाय नमः निराभासाय नमः नित्यतृप्ताय नमः निर्गुणाय नमः निरुपद्रवाय नमः गदाधराय नमः शाङ्गपाणये नमः नन्दकिने नमः शङ्खधारकाय नमः अनेकमूर्तये नमः अव्यक्ताय नमः कटिहस्ताय नमः वरप्रदाय नमः अनेकात्मने नमः दीनबन्धवे नमः आर्तलोकाभयप्रदायकाय नमः आकाशराजवरदाय नमः दामोदराय नमः जगत्पालाय नमः पापट्टाय नमः भक्तवत्सलाय नमः त्रिविक्रमाय नमः शुंशुमाराय नमः जटामकुटशोभिताय नमः नीलमेघस्यामतरवे नमः बिल्वपत्रार्चनप्रियाय नमः जगद्व्यापिने नमः जगत्कर्त्रे नमः जगत्पतये नमः चिन्तितार्थप्रदाय नमः जिष्णवे नमः दशरूपवते नमः देवकी नन्दनाय नमः शौर्ये नमः हजग्रीवाय नमः जनार्दनाय नमः कन्याश्रवणतारेज्याय नमः पीताम्बरधराय नमः अनघाय नमः वनमानने नमः पद्मनाभाय नमः मृगयासक्तमानसाय नमः अश्वारूढाय नमः खड्गधारणे नमः सच्चिदानन्दरूपाय नमः जगन्मङ्गलदायकाय नमः यज्ञरूपाय नमः यज्ञभोक्त्रे नमः चिन्मयाय नमः परमेश्वराय नमः परमार्थप्रदायकाय नमः परात्पराय नमः शान्ताय नमः श्रीमते नमः दोर्दण्डविक्रमाय नमः परात्पराय नमः परब्रह्मणे नमः श्रीविभवे नमः जगदीश्वराय नमो नमः नानाविध परिमल पत्र पुष्प अक्षत पूजान् समर्पयामि स्वामिन् सर्वजगन्नाथाय पूजावसानकं तावत् प्रीति भावेन दीपेऽस्मिन् सन्निधिं कुरु आग्रापयामि वनस्पत्यद्भवेदि वेगणाग्निते सैतः सर्वदेवानां धूपोऽयं प्रतिगृह्यते श्रीकल्याणवेङ्कटेश्वराय नमः धूपमाग्रापयामि दीपं दर्शयामि धूपदीपानां पुनरुद्धारमनं समर्पयामि नैवेद्यं ओम प्राणाय स्वाहा प्राणाय स्वाहा मध्ये मध्ये वाणीं समर्पयामि अमृताभिधानमसि पुत्राभोजनं समर्पयामि हस्तोगेवलै सकर्पूरे అక్షంతలు వేసి నమస్కారం చేసుకోండి తాంబూలం ప్రతి అక్షంతలు వేసి తాంబూలం ప్రతిగృష్టాన్ తాంబూలధరణానందరోద్ధారం సమర్పయామి అఘోరే ప్రతినీరాజనో నమస్కారోమి ఏడుగుండలవాడ వెంకటరమణ आत्मप्रदक्षिणमस्काराणि समर्पयामि पुनः पूजां करिष्ये छत्रमाच्छादयामि चामराभ्यां वेदयामि नृत्यं वेदुषापयामि मार्गोच्यामि अश्वानारोहयामि गजानारोहयामि राजोपयामि राजोपचार इंद्रोपचार भक्तोपचार शंखोपचार इष्टोपचार मंत्रोपचार पूजां समर्पयामि अनेन भगवान् सर्वात्मकः श्री कल्याण वेंकटेश्वर स्वामी देवता सुप्रीता सुप्रसन्ना वरदा भवन्तु एतत् फलं सर्वं श्री कल्याण वेंकटेश्वर स्वामी देवता अर्पणमस्तु అందుకోండి బాబాయ్ ప్లేట్ తీసుకోండి स्वामिन् सर्वजगन्नाथाय यावत् पूजावसानकं तावत्त्वं वेद भावेन विदेस्मिन् सन्निधं कुरु आसंज्ञा अपाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि शुद्ध आचमनीयं समर्पयामि हस्तयुग्म आभरणार्थम् अक्षतान् समर्पयामि प्रकृत्यै नमः विकृत्यै नमः विद्यायै नमः सर्व
सर्वभूतहितप्रदायै नमः श्रद्धायै नमः रक्षाबन्धनदेवताभ्यो नमः नानाविधपरिमलपत्रपुष्पाक्षतान् समर्पयामि धूपमाग्रापयामि दीपं दर्शयामि नैवेद्यं प्रोक्ष्यापरहिष्का पुण्डरीकाक्ष यज्ञोपवीतसहित रक्षाबन्धनदेवताभ्यो नमः कदलीफलं निवेदयामि प्राणाय अपानम् सप्तर्षि मंडल पर्यंतम ओम चरणं पवित्रं यदतं पुराणं येन भूतस्तदस्तुतानि तेन पवित्रेण शब्देन भूतादि पापानमराजितरेम नमो ब्रह्मण्य देवाय गो ब्रह्मण्याय जगद्धिताय कृष्णाय गोविन्दाय नमो नमोऽस्मनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोर्वाहवे सहस्रनाम्ने पुरुषाय सहस्रे सहस्रकोटि गुणाय ओम मय्यमो मय्यशो मय्येन्द्रियं वीर्यं तत्सुलंजन्नि आ काळक अस्पस्त्र बोटी పెట్టాలి मधुवर्गः ओम जय विद्यादि यशोसि यशसो यशोसि ब्रह्मणो दीप्तिरसि तम्मा प्रियं प्रजानां कुर्वधिपतं पशूनां गुरुवधिपतं पशूनां यात्रावरस्यादलौ अपयायकदेश आनयमाने वरोधिराजोतो होसीति इदं जपेतो विराजोतो होसि विराजोतोऽहमसि यास्मवद्याज विराजा यन्मधुनामधव्यं परममन्नाभ्यं वीर्यं तेनाहं मधुनामधव्येन परमेणान्नाभ्येन वीर्येण परमो नादोमधव्योसानि सकृत्प्रास्या मूर्धर्विसर मधुपर्गः ओम समुद्रं वप्रेण विस्पाञ्जानि भवेच्छला అమ్మ మీరు ఆ చెంపు తీసుకోవాలి ఆడవాళ్ళు మగవాళ్ళు చెయ్యి ఆ కప్పుల పావడం మీద అలా పెట్టాలి మీరు తీసుకోండి అంజలో ఓం నమాత్రమాలయతే వేదయేవాస్యాం దదామదాతే ప్రజయాయ మనుష్య పూర్ణః గౌరస్య పాద పాపానందహి అలా పెట్టి దాంట్లో కింద అక్షతలు వేయాలండి ఓం గౌరస్య పాద పాపానందహి మమత प्रभञ्जन सेना प्रमणो यदा जयन्नस्माकमे विदारधानाम् शतमन् गिरीन्द्रः दुष्यवनः प्रतनाषाढलिज्योऽस्माकं सेनामधुप्रयुत्सो नेता बृहस्पतिर्दक्षिणा जग्गः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो इन्द्वग्रे वृष्टावरणश्च राज्ञ आदित्यानां मरुताघोषद्धवुक्लौ महामनसां भवनस्य मानां घोषो देवानां जयधामदस्तात्
समृदेशो ध्वजेष्वस्माकय्या इषभस्तादिगन्तो अस्माकं वीरामुत्तरे भवन्तु स्मानु देवा हवदाहवेशो गरुडयमगवन्नायुधान् युत्सत्वरां मामकारा ऐरावस्तन्तु बाहवः इन्द्रो यश्चर्म यच्छत्वना दृश्या यथा सदा परापतरभ्ये ब्रह्म जगोदिता दशामित्रान् प्रविशमैषां कञ्चनोऽस्युजः मर्माण्डिते वर्मभिश्चातजामुजामस्पाराजामृतेनाभिवस्ता वरिवस्ते स्तुतिं द्वन्द्वामनु सप्त ऋषिः मंडल पर्यंतम कृतवर्षे सहस्र अवसाने एकैक भानु लीलामार्ज विग्रहाय सप्तगिरिवासाय यामहाराजवर्मणो नप्रे चतुस्सागर पर्यन्तं गो ब्राह्मणेभ्यः शुभं भवतु आङ्गेर्त भारत भारद्वाज प्रवरान्विता भारद्वाज गोत्रः भक्तो वत्सलः कल्पध्रुवाय नित्य कल्याण वैभवाय श्रीकृष्ण तत्त्वात्मने अपराकृत पंचो उपनिषत् स्वरूपाय नारायण स्वरूपाय ओम चतुस्सागर पर्यन्तं गो ब्राह्मणेभ्यः शुभं भवतु सौभाग्य विश्वंबर निराकार निर्गुणसाकार पंचार्णय प्रवरान्विता सौभाग्य सगोत्रोद्भवस्य विश्वंबर शर्मणो नप्त्रीं चतुस्सागर पर्यन्तं गो ब्राह्मणेभ्यः शुभं भवतु सौभाग्य विश्वंबर निराकार निर्गुणसाकार पंचार्णय प्रवरान्विता सौभाग्य सगोत्रोद्भवस्य रत्नाकर शर्मणः पौत्रीं चतुस्सागर पर्यन्तं गो ब्राह्मणेभ्यः शुभं भवतु सौभाग्य विश्वंभर निराकार निर्गुण साकार पंचार्णय प्रवरान्विता सौभाग्य सगोत्रोद्भवस्य क्षीरसागर शर्मणः पुत्रीं चतुस्सागर पर्यन्तं गो ब्राह्मणेभ्यः शुभं भवतु सौभाग्य विश्वंभर निराकार निर्गुण साकार पंचार्णय प्रवरान्विता सौभाग्य सगोत्रोद्भवीं साक्षात् अखिलांड कोटि ब्रह्मांड नायकीं साक्षात सृष्टि स्थिति लयकारकीं साक्षात लक्ष्मीनाम्नीं कन्यां ओम चतुस्सागर पर्यन्तं गो ब्राह्मणेभ्यः शुभं भवतु आत्रेयसा अर्चनानसा सावास्य श्रियार्षीय प्रवरान्विता आत्रेय सगोत्रोद्भवां साक्षात् आकाश महाराज वर्मणः पुत्रीं चतुस्सागर पर्यन्तं गो ब्राह्मणेभ्यः शुभं भवतु आत्रेयसा अर्चनादसा सावास्य त्रयार्षे प्रवरान्विता आत्रेय सगोत्रोद्भवस्य साक्षात् अखिलांड कोटि ब्रह्मांड नायकीं भोजाः कन्ये मे देहि बाष्पयोः कन्ये मे पृष्ठतो भोजास्पत्तानान् మోక్షమాప్నుయాతు అందరూ కూడా నమస్కారం చేసుకొని చెప్పండి ధర్మేచ వెంకటేశః నాతిచరామి ధర్మేచ అర్థేచ కామేచ త్వయైషా నాతి చరితవ్య వెంకటేశః నాతిచరామి ఈ మాట చెప్పి పద్మావతి అమ్మవారిని అలివేలవంగ అమ్మవారిని ఆ యొక్క స్వామి చేతిలో పెట్టేశామండి. అందరూ కూడా శ్రద్ధగా నమస్కారం చేసుకోండి అయ్యా. సహజంగా మన కుటుంబంలో వివాహం అయితే మన గృహం మొత్తము కూడా వృద్ధి చెందుతుంది, వంశం అభివృద్ధి చెందుతుంది. అదే విధంగా మన పిల్లలు కూడా బాగుంటుంది. అందుకనే అందరూ అంటారు సర్వే జనాః సుఖినో భవంతు. ఎప్పుడూ కూడా మంగళకరంగా ఉండాలి కాబట్టి, మంగళకరమైన కార్యక్రమాలు చేయాలి కాబట్టి ఆ యొక్క అమ్మవారిద్దరిని కూడా స్వామి చేతిలో పెట్టాము. ఇదే విధంగా మన యొక్క గృహంలో కళ్యాణం నిత్యము కూడా కళ్యాణంగా ఉండాలని చెప్పేసి అందరూ కూడా శ్రద్ధగా దంపతులందరికీ కూడా నమస్కారం చేసుకోండి. ఓం దేవస్యత్పాద వితః ప్రథమే అస్మినారాభ్యాం గోష్ఠాస్తాభ్యాం గరుడధ్వజం గరుడిదం గోవర్ధనం గోకులం సావధాన ముహూర్తే సావధాన శుభలగ్నే సావధాన శ్రీలక్ష్మీ నారాయణ సిద్ధ్యా సావధాన శ్రీరామపత్ని జనకస్య పుత్రే సీతాంగనా సుందర కోమలాంగీ శ్రీ విష్ణుపత్ని భువనైకమాత వధూవరాభ్యాం వరదా భవంతు సావధాన సావధాన ముహూర్తే సావధాన
नो देवान् मनुष्योरगान् संस्थातुं करुणानिधिः करुणयो मार्ताण्डवो सेययो कौसल्यानि जगर्भसम्भवभृते जन्मन्य साधारणे जाते श्रीरघुनायकस्य जननो देयादिनो मङ्गलो सावधान सुमुहूर्ते सावधान शुभलग्ने सावधान श्रीलक्ष्मीनारायण ध्यान सावधान कांची ब्रह्मपुरी महेंद्र नगरी मायापुरी श्रीपुरी काशी सिद्धपुरी विराट नगरी लंका लका द्वारका किष्किंधा मिथिला तदैव मधुरावन्तं च वृन्दावनं साङ्केताक्ष्यपुरी गजाह्वयपुरी कुर्वन्तु वां मङ्गलं सावधान सुमुहूर्ते सावधान शुभलग्ने सावधान श्रीलक्ष्मीनारायण ध्यान सावधान दीवं गरुडध्वजो गणपतिः गंगाधरो गौतमो गौरीशो कवयो गुहं गुहपतिर्गोवर्धनो गोकुलम् गौरी श्रीमय गोपतिर्गृहपतिर्गोदावरी गोझरी गान्धारी गजगामिनी गजपुरी कुर्वन्तु मां मङ्गलम् सावधान सुमुहूर्ते सावधान शुभलग्ने सावधान श्रीलक्ष्मीनारायण ध्यान सावधान गाण्डीवं गरुडध्वजो गणपतिः गंगाधरो गौतमो गौरीशो कवयो गृहं गृहपतिः गोवर्धनो गोकुलं गौरी श्रीमय गोपतिर्गृहपति गोदावरी गोकुरी गान्धारी गजगामिनी सावधान सुमुहूर्ते सावधान शुभलग्ने सावधान श्रीलक्ष्मी आवाहयामि गौर्यै नमः हस्तयो अर्घ्यं समर्पयामि गौर्यै नमः शुद्धमातमनीयो समर्पयामि गौर्यै नमः शुद्धोदकस्नानो समर्पयामि गौर्यै नमः महाभरणो समर्पयामि गौर्यै नमः गन्धाक्षतां समर्पयामि गौर्यै नमः दरिद्रादिकुङ्कुमविलेपनम् ॐ रजताचलश्रकाय नमः ओम विकृत्ये नमः ओम शुद्धाय नमः ओम भूत्ये नमः ओम शरभ्ये नमः ओम परमात्माय नमः ओम आदे नमः ओम पद्मालयाय नमः ओम पद्माय नमः ओम सुदे नमः ओम स्वाहाय नमः ओम सुदाय नमः ओम सुधाय नमः ओम धन्याय नमः ओम रन्याय नमः ओम लक्ष्मी नमः ओम नित्यपुष्टाय नमः ओम पार्वत्ये नमः ओम आदित्ये नमः ओम नित्ये नमः ओम देवताय नमः ओम रसारण्ये नमः ओम कमलाय नमः ओम कान्ताय नमः गौरी देवताय नमः प्रत्यक्षदे मन्दर्शयामि भूदिवानान्तरं ताजवनं समर्पयामि नैवेद्यं ददामि
सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः कान्ताय कल्याणनिधये श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् नमः पार्वतीपदये हर हर महादेव शिखाया मध्ये परमात्मा व्यवस्थितः ब्रह्मस्वहरिसेन्द्रसोऽक्षरः परमस्वरा राजाय प्रसंयसाहिने नमो वयं वै श्रवणाय कुर्महे कामाय मह्यं रामेश्वरो वै श्रवणो ददातु चिन्त्य प्रदक्षिण पदे पदे मामोऽहं पावकर्माहं पापात्मा पापसम्भवः कृपया देव शरणागतवत्सलः तस्मात् कारुण्य भावेन रक्ष रक्ष जनार्दन वेङ्कटेश नमस्काराणि समर्पयामि पुनः पूजां करिष्ये हे देवदेवोत्तम सार्वभौम भगवान् लघुवट ब्रह्माण्ड नायक वेंकटेश्वर स्वरूप श्री कल्याण वेंकटेश्वर स्वामी देवता सप्तवार व्रतानंतरे कल्याणोत्सवानंतरे ओम छत्रप्रिये छत्रमवधारय ओम आशास्ते यजमानवसो आशास्ते स्वमाशास्ते प्रजातमनस्यामाशास्ते उत्तरां देवयज्ञामाशास्ते भूयो विष्करणमाशास्ते लघुवट ब्रह्माण्ड नायक वेंकटेश्वर श्री कल्याण वेंकटेश्वर स्वामिने नमः सर्वपूजानन्तरे सप्तवार व्रतानन्तरे कल्याणानन्तरे चतुर्वेद पारायण मध्ये ऋग्वेद प्रिये ऋग्वेदमवधारय देवो भव आचार्य देवो भव आचार्य देवो भव अतिथि देवो भव నమస్కారం చేసుకొని 7 వారాల వ్రతం మొట్టమొదటిగా ప్రతి శనివారం రోజు ఉదయాన్నే అంటే 7:30 లోపు లోపల చేసుకోవచ్చు. కాబట్టి ఎవరికైనా పనులు ఆటంకం తెలిసినా లేదా ఇంట్లో ఏదైనా శుభకార్యాలు జరగాలని చెప్పి కోరుకుంటున్నా కూడా వాళ్ళందరూ కూడా ఈ 7 వారాల వ్రతాన్ని కిరణ్ రండి విశ్వనాథం గారు విశ్వనాథం గారు వెంకటేశ్వర స్వామి అనుగ్రహ ప్రసాద టైగర్ కొంచెం స్టెప్ బ్యాక్ బాస్ వాళ్ళ వరకు సుదర్శన్ రావు నలుగురికి సమకుటుంబాల వెంకటేశ్వర స్వామి నామదేశ్య ధర్మపత్ని సమేతస్య येन देवा पवित्रेण आत्मानं वदते सदा येन शास्त्रधारेण पावमान्यः पुरन्तम राजावत्यं पवित्रं सुदोध्यामगो हिरण्मयो येन ब्रह्मविदो
హర్షవర్ధన్ నామధేయ గౌరీ